अथ 50 सर्गः। तमुद्वीक्ष्य महाबाहुः पिङ्गाक्षम् पुरतः स्थितम् रोषेण महताविष्टो रावणो लोकरावणः शङ्काहतात्मा दध्यौ स कपीन्द्रम् तेजसावृतम् किमेष भगवान्नन्दी भवेत् साक्षादिहागतः येन शप्तोऽस्मि कैलासे मया प्रहसिते पुरा सोऽयम् वानरमूर्तिः स्यात् किम् स्विद्बाणोऽपि वासुरः स राजारोषताम् राक्षः प्रहस्तम् मन्त्रिसत्तमम् कालयुक्तमुवाचेदम् वचो विपुलमर्थवत् दुरात्मा पृच्छ्यतामेष कुतः किम् वास्य कारणम् वनभङ्गे च कोऽस्यार्थो राक्षसानाम् च तर्जने मत्पुरीमप्रधृष्याम् वै गमने किम् प्रयोजनम् आयोधने वा किम् कार्यम् पृच्छ्यतामेष दुर्मतिः रावणस्य वचः श्रुत्वा प्रहस्तो वाक्यमब्रवीत् समाश्वसि हि भद्रम् तेन भीः कार्यात् त्वया कपे यदि तावत्त्वमिन्द्रेण प्रेषितो रावणालयम् तत्त्वमाख्याहि माते भूद्भयम् वानरमोक्ष्यसे यदि वैश्रवणस्य त्वम् यमस्य वरुणस्य च चारुरूपमिदम् कृत्वा प्रविष्टो नः पुरीमिमाम् विष्णुना प्रेषितो वापि दूतो विजयकाङ्क्षिणा न हि ते वानरम् तेजो रूपमात्रम् तु वानरम् तत्त्वतः कथयस्वाद्य ततो वानरमोक्ष्यसे अनृतम् वदतश्चापि दुर्लभम् तव जीवितम् अथवा यन्निमित्तस्ते प्रवेशो रावणालये एवमुक्तो हरिवरस्तदा रक्षो गणेश्वरम् अब्रवीन्नास्मि शक्रस्य यमस्य वरुणस्य च धनदेन न मे सख्यम् विष्णुना नास्मि चोदितः जातिरेव मम त्वेषा वानरोऽहमिहागतः दर्शने राक्षसेन्द्रस्य तदिदम् दुर्लभम् मया वनम् राक्षसराजस्य दर्शनार्थम् विनाशितम् ततस्ते राक्षसाः प्राप्ता बलिनो युद्धकाङ्क्षिणः रक्षणार्थम् च देहस्य प्रतियुद्धा मया रणे अस्त्रपाशैर्न शक्योऽहम् बद्धुम् देवासुरैरपि पितामहादेशवरो ममापि हि समागतः राजानम् द्रष्टुकामेन मयास्त्रमनुवर्तितम् विमुक्तोऽप्यहमस्त्रेण राक्षसैस्त्वभिवेदितः केनचिद्रामकार्येण आगतोऽस्मि तवान्तिकम् दूतोऽहमिति विज्ञाय राघवस्यामि तौजसः श्रूयतामेव वचनम् मम पथ्यमिदम् प्रभो इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 50 सर्गः।